श्रीबुधाष्टोत्तर शतनाम स्तोत्रम्। बुधो बुधार्चितः सौम्य सौम्यचित्तः शुभप्रदः दृढव्रतो दृढबलः श्रुतिजालप्रबोधकः सत्यवासः सत्यवचा श्रेयसां पतिरव्ययः सोमज सुखद श्रीमान् सोमवंश प्रदीपकः वेदवित् वेदतत्त्वज्ञो वेदान्तज्ञान भास्करः विद्याविचक्षण विदुर्विद्वत् प्रीतिकरो रिजः विश्वानुकूल संचारी विशेष विनयान्वितः विविधागम सारज्ञो वीर्यवान् विगतज्वरः त्रिवर्गफलदोऽनन्तः त्रिदशाधिपपूजितः बुद्धिमान् बहुशास्त्रज्ञो बलीबन्धविमोचकः वक्रातिवक्रगमनो वासवो वसुधाधिपः प्रसादवदनो वन्द्यो वरेण्यो वाग्विलक्षणः सत्यवान् सत्यसङ्कल्पः सत्यबन्धि सदादरः सर्वरोगप्रशमनः सर्वमृत्युनिवारकः वाणिज्यनिपुणो वश्यो वाताङ्गी वातरोगहृत् स्थूलस्थैर्यगुणाध्यक्षः स्थूलसूक्ष्माधिकारणः अप्रकाशः प्रकाशात्मा घनो गगनभूषणः विधिस्तुत्यो विशालाक्षो विद्वज्जनमनोहरः चारुशीलः स्वप्रकाशो चपलश्च जितेन्द्रियः उदग्मुखो मखासक्तो मगधाधिपतिर्हरः सौम्यवत्सरसञ्जातः सोमप्रियकरः सुखी सिंहाधिरूढः सर्वज्ञः शिखिवर्णः शिवङ्करः पीताम्बरो पीतवपुः पीतच्छत्रध्वजाङ्कितः खड्गचर्मधरः कार्यकर्ता कलुषहारकः आत्रेयगोत्रजोऽत्यन्त विनयो विश्वपावनः चाम्पेयपुष्पसङ्काशः चारण चारुभूषणः वीतरागो वीतभयो विशुद्धकनकप्रभः बन्धुप्रियो बन्धयुक्तो वनमण्डलसंश्रितः अर्केशानप्रदेशस्थतरकशास्त्रविशारदः प्रशान्तः प्रीतिसंयुक्तः प्रियकृत् प्रियभाषणः मेधावी माधवासक्तो मिथुनाधिपतिः सुधी कन्याराशिप्रियकामप्रदो घनफलाशरः बुधस्येवं प्रकारेण नाम्नामष्टोत्तरं शतं सम्पूज्य विधिवत् कर्ता सर्वान् कामान् अवाप्नुयात्।